लोकरक्षकम् अनायकैकनायकं विनाशिदेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् नमामि तं विनायकम् नतीतरातिभीकरं नवोदितार्थभास्वरं नमः सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरीभवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् आत्मजम् अचिन्त्यरूपमन्तहीनं मन्तराय ग्रन्थनं हृदन्तरे निरन्तरं वसन्तमिव योगिनां तमेकदन्तमिव